उपसङ्गमित्वा भगवन्तम् अभिवादयित्वा एकमन्तम् अट्ठासी एकमन्तम् हिताख्यो सा देवता भगवन्तम् गाथाय अज्झभासि। बहुदेवा मनुष्या च मङ्गलानि अचिन्तयन् आकङ्क्षमानसोत्थानम् ब्रूहि मङ्गलमोत्तमम् ब्रूहि मङ्गलमोत्तमम् ब्रूहि मङ्गलमोत्तमम्। असेवना च बालानाम् पण्डितानां च सेवनाम् पूजा च पूजनीयानाम् एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम्। पतिरूपदेशवासो च भोगे च कथा पुण्यता आत्तसम्मा फणिदी च एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम्। बाहु सचं च सिक्कं च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम्। उपत्थानम् उत्तदारस्य सङ्गहो अनाकुला च सम्मन्ता एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम्। दानं च धम्मचर्या च ज्ञातकानं च सङ्गहो अनवज्जानि कर्माणि एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम्। आरति विरति पापा मज्जपाना च संयमो अप्रमादो च धम्मेषु एतं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम्। कारवो च निवातो च सन्तुष्टि च कथन्युता कालेन धम्मश्रवणम् एतं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम्। सोमच सदा श्रवणानं च दर्शनम् कालेन धम्मसागरश्च एतं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम्। तपो च ब्रह्मचर्यं च आर्यसत्यानदर्शनम् निर्माणसच्चिक्रिया च एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम्। पुट्टस्य लोकधर्मेः चित्तं यस्य न कम्पति अशोकं विरजं क्षेमम् एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम्। एतादृशानि